यम अष्टकं सावित्री उवाच तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहं समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम शमनमिति तं प्रणमाम्यहं येनान्तश्च कृतो विश्वे सर्वेषां जीविनां परां कामानुरूपं कालेन तं कृतां तं नमाम्यहं बिभर्ति दण्डं दण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरः यः शास्ता सर्वजीविनां विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुनिवार्यं च तं कालं प्रणमाम्यहं तपस्वी ब्रह्मनिष्ठो यः संयमी सञ्जितेन्द्रियः जीवानां कर्मफलदस्तं यमं प्रणमाम्यहं स्वात्मारामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहं यज्जन्म ब्रह्मणोंशेन ज्वलन्तं ब्रह्मतेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम् इत्युक्त्वा सा च सावित्री प्रणनाम यमं मुने यमस्तां शक्तिभजनं कर्मपाकम उवाचः इदं यमष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते महापापी यदि पठेत् नित्यं भक्तिसमन्वितः यमः करोति संशुद्धं काव्यव्यूहेन निश्चितम् इति श्रीमद्देवी भागवते महापुराणे नवमस्कन्धे 31 अध्यायः।